सम्मद्भयस्तस्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यसत्ता शरीरिणः अनाशीनः प्रमेयस्य तस्माद् युद्धस्य भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीत नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदविनाशिनं नित्यं येनमजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्नानि संयाति नवानि देहि नैनं छिन्दन्ति सस्राणि नैनं दहति पावकाः न चैनं क्लेदयन्तापो न शोषयति मारुताः